नियतं सङ्गरहितं। नियतं सङ्गरहितं। अरागद्वेषतः कृतम्। अरागद्वेषतः कृतम्। अफलप्रेप्सुना कर्म। अफलप्रेप्सुना कर्म। यत्तत् सात्विकमुच्यते। यत्तत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म। यत्तु कामेप्सुना कर्म। साहङ्कारेण वा पुनः। साहङ्कारेण वा पुनः। क्रियते बहुलायासं। क्रियते बहुलायासं। तद्राजसमुदाहृतं। तद्राजसमुदाहृतम्। नियतं सङ्गरहितम् अरागद्वेषतः कृतम्। अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः। क्रियते बहुलायासं तद्राजसमुदाहृतम्।